संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने त्वा प्रत्ययांतों के बारे में जानकारी प्राप्त की। इस पाठ में पहले उनके बारे में थोड़ा और अभ्यास करेंगे और बाद में कुछ विरोधार्थक शब्दों का भी अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। वयं संभाषणस्य अभ्यासं कुर्मः। पूर्वतन पाठे त्वा इत्यस्य अभ्यासं कृतवन्तः। तस्य पुनस्मरणं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः एकं वाक्यं कुर्वन्तु। उदाहरणार्थं बालकः शालां गच्छति, पुस्तकं पठति। बालकः शालां गत्वा पुस्तकं पठति। ज्ञातं वा? उत्तमम्। सः भजनं करोति, भोजनं करोति। सः भजनं कृत्वा भोजनं करोति। सज्जनः श्लोकं पठति, आहारं स्वीकरोति। सज्जनः श्लोकं पठित्वा आहारं स्वीकरोति। अहं फलं खादितवान्, जलं पीतवान्। अहं फलं खादित्वा जलं पीतवान्। सा पत्रं लिखितवती, प्रेषितवती। सा पत्रं लिखित्वा प्रेषितवती। भवान् धनं ददातु, पुस्तकं नयतु। भवान् धनं दत्त्वा पुस्तकं नयतु। वयं पठामः, लिखामः। वयं पठित्वा लिखामः। सः स्नानं करोति, भोजनं करोति। सः स्नानं कृत्वा भोजनं करोति। सः धनं ददाति, पुस्तकं स्वीकरोति। सः धनं दत्त्वा पुस्तकं स्वीकरोति। सः क्रीडति, पठति। सः क्रीडित्वा पठति। सः श्लोकं वदति, उपविशति। सः श्लोकं उक्त्वा उपविशति। सः चित्रं पश्यति, सन्तुष्टः भवति। सः चित्रं दृष्ट्वा सन्तुष्टः भवति। उत्तमम्। इदानीम् ईदृशवाक्यानाम् अभ्यासं कुर्मः। यथा बालकः विद्यालयं गत्वा पुस्तकं पठित्वा गृहम् आगच्छति। वाक्ये त्वा द्वयम् अस्ति। तादृशवाक्यं वदन्ति वा? भवान् वदतु। अहं स्नानं कृत्वा पूजां कृत्वा विद्यालयं गच्छामि। उत्तमम्। अहं मन्दिरं गत्वा नमस्कारं कृत्वा गृहम् आगच्छामि। अहं क्रीडित्वा गृहं गत्वा मन्दिरं गच्छामि। शिशुः पतित्वा रोदनं कृत्वा गृहम् आगच्छति। उत्तमम्। अहं फलं खादित्वा जलं पीत्वा जलं पीत्वा शालां गच्छामि। उत्तमम्। अहम् आपणं गत्वा धनं दत्त्वा पुस्तकं स्वीकरोमि। उत्तमम्। माता स्नानं कृत्वा पूजां कृत्वा आहारं स्वीकरोति। सः पठित्वा लिखित्वा शालां गच्छति। भवती वदतु। अहं चित्रमन्दिरं गत्वा चित्रं दृष्ट्वा गृहम् आगच्छामि। उत्तमम्। अहं सङ्गीतं श्रुत्वा ज्ञात्वा सन्तोषम् अनुभवामि। उत्तमम्। अहं प्रश्नं पृष्ट्वा उत्तरं ज्ञात्वा लिखामि। उत्तमम्। इदानीं वयं मिलित्वा एकैकं वाक्यं दीर्घं वदामः। भवान् आरम्भं करोतु। एकं त्वा भवति। अहं गृहं गत्वा।
स्यूतं स्थापयित्वा उत्तमम् क्षीरं पीत्वा गृहपाठं लिखित्वा क्रीडित्वा प्रार्थनां कृत्वा भोजनं करोमि। उत्तमम्। इदानीम् एकं वाक्यं समाप्तम्। पुनः अन्यस्य वाक्यस्य आरम्भं करोति वा? अहम् उद्यानं गत्वा विहारं कृत्वा चलनचित्रं दृष्ट्वा भोजनालयं गत्वा चायं पीत्वा धनं दत्वा गृहं गच्छामि। उत्तमम्। उत्तमवाक्यं। भवान् आरम्भं करोतु अन्यस्य वाक्यस्य। अहं देवालयं गत्वा पुष्पम् अर्पयित्वा पूजां कृत्वा नीराजनं कृत्वा देवं नत्वा प्रसादं खादित्वा गृहम् आगच्छामि। उत्तमम् उत्तमम्। इदानीं बन्धुवाचकशब्दान् जानीमः। रामस्य पिता दशरथः, रामस्य माता कौसल्या। रामस्य पिता दशरथः, रामस्य पिता दशरथः, रामस्य माता कौसल्या। मम पिता गणपतिः। भवतः पिता कः? मम पिता श्रीराम रेड्डी। उत्तमम्। भवतः पिता कः? मम पिता अनिल कुमारः। उत्तमम्। भवत्याः पिता कः? मम पिता शङ्करः। उत्तमम्। भवत्याः पिता कः? मम पिता चन्नगङ्गय्यः। उत्तमम्। भवत्याः माता का? मम माता निर्मला। उत्तमम्। भवत्याः माता का? मम माता उषा। भवतः माता का? मम माता मंगला। उत्तमम्। भवतः माता का? मम माता मञ्जुळा। उत्तमम्। मम माता पार्वती। भवतः माता का? मम माता कलावाणी। उत्तमम् उत्तमम्। द्रौपदी द्रुपदराजस्य पुत्री। इदानीं का कस्य पुत्री इति वदन्ति वा? वदतु। सीता जनकस्य पुत्री। उत्तमम् दाक्षायणी दक्षस्य पुत्री। उत्तमम्। पार्वती पर्वतराजस्य पुत्री। लक्ष्मीः समुद्रराजस्य पुत्री। इंदिरा गांधी नेहरू महोदयस्य पुत्री। लवस्य पिता रामः। लवस्य पितामहः दशरथः। लवस्य पितामही कौसल्या। लवस्य पितामही कौसल्या। भवतः पितामहः अस्ति वा? मम पितामहः नास्ति। भवत्याः पितामही अस्ति वा? मम पितामही अस्ति। उत्तमम् उत्तमम्। पाण्डुमहाराजस्य पुत्रः अर्जुनः। अर्जुनस्य पुत्रः अभिमन्युः। पाण्डुराजस्य पौत्रः अभिमन्युः। ज्ञातं वा? पाण्डुराजस्य पुत्रः भीमः। भीमस्य पुत्रः घटोत्कचः। पाण्डुराजस्य पौत्रः घटोत्कचः। पुत्रस्य पुत्रः पौत्रः, पुत्रस्य पुत्री पौत्री। लक्ष्मणस्य अग्रजः रामः। भरतस्य अग्रजः लक्ष्मणः। अर्जुनस्य अग्रजः भीमः। भीमस्य अग्रजः युधिष्ठिरः। रामस्य अनुजः लक्ष्मणः। रावणस्य अनुजा शूर्पणखा। दुर्योधनस्य अनुजा दुश्शला। भवतः अग्रजः अस्ति वा? मम अग्रजः अस्ति। अग्रजस्य नाम किम्? मम अग्रजस्य नाम अजेयः। भवतः अग्रजः अस्ति वा? मम अग्रजः नास्ति। भवतः अग्रजः अस्ति वा? मम अग्रजः नास्ति। भवत्याः अग्रजः अस्ति वा? मम अग्रजः अस्ति। अग्रजस्य नाम किम्? मम अग्रजस्य नाम गुरुप्रसादः। अग्रजस्य नाम गुरुप्रसादः। मम अग्रजस्य नाम गुरुप्रसादः। भवत्याः अग्रजस्य नाम किम्?
मम अग्रजस्य नाम तेजसः। उत्तमम्। अपने रिश्तेदारों के नाम संस्कृत में कैसे बताना है यह आप समझ गए। हर एक संबंधी के लिए संस्कृत में अलग अलग शब्द हैं। युतकं पुरातनयुतकं, युतकं पुरातनयुतकं। नूतनयुतकं, नूतनयुतकं। पुरातनपुस्तकं, पुरातनपुस्तकं। नूतनपुस्तकं, नूतनपुस्तकं। पुरातनघटी, पुरातनघटी। नूतनघटी, नूतनघटी। मम गृहे नूतनकार्यानम् अस्ति, मम गृहे नूतनकार्यानम् अस्ति। भवतः गृहे किं नूतनम् अस्ति? मम गृहे नूतनं दूरदर्शनम् अस्ति। उत्तमम्। मम गृहे नूतना दूरवाणी अस्ति। उत्तमम्। मम गृहे नूतनं सङ्गणकम् अस्ति। उत्तमम्। मम गृहं नूतनम्। उत्तमम्। मम कङ्कणं नूतनम् अस्ति। उत्तमम्। मम घटी नूतना अस्ति। उत्तमम्। एषा मम नूतनसखी। उत्तमम्, उत्तमम्। मम घटी पुरातनघटी, मम घटी पुरातनघटी। मम घटी पुरातनघटी। भवत्याः घटी अपि पुरातनघटी। मम गृहं पुरातनगृहम्। उत्तमम्। एतत् पुरातनकरवस्त्रम्। एषा पुरातनलेखनी। भवतः लेखनी नूतनलेखनी वा पुरातनलेखनी वा? मम लेखनी नूतनलेखनी। भवत्याः हारः नूतनहारः वा? मम हारः नूतनहारः। उत्तमम्। भवत्याः वस्त्रं नूतनवस्त्रं वा? आम्, मम वस्त्रं नूतनवस्त्रम्। भवत्याः घटी नूतनघटी वा पुरातनघटी वा? मम घटी नूतनघटी। उत्तमम्। पुरातनम नूतनम। ये दोनों विरोधार्थक शब्द हैं। इनका अर्थ तो आप जान ही गए होंगे। चषके किंचित जलम अस्ति, चषके किंचित जलम अस्ति। कूप्यां बहु जलम अस्ति, कूप्यां बहु जलम अस्ति। अहम किंचित जलम पिबामि। जलम इच्छति वा? हाँ, इच्छति। किंचित। भवती किंचित जलम पिबति वा बहु जलम पिबति वा? किञ्चित् जलं पिबामि। उत्तमम्। सः किंचित जलम पिबति वा बहु जलम पिबति वा? किञ्चित् जलं। उत्तमम्। अहं बहु अन्नं खादामि। एषा बहु क्रीडति। अद्य बहु गृहपाठः अस्ति। अहं बहु वदामि। अहं बहु खादामि किंचित कार्यं करोमि। अहं बहु लिखामि किञ्चित् खादामि। अहं बहु लिखामि किञ्चित् वदामि। समुद्रे बहु जलमस्ति, नद्यां बहु जलमस्ति, नगरे बहु जनाः सन्ति। मम गृहे बहु जनाः सन्ति। मम कोशे बहु धनम् अस्ति। बहु किंचित। बहुत और कम, इस अर्थ में इन दोनों विरोधार्थक शब्दों का प्रयोग किया जाता है। एषः दण्डः ह्रस्वः अस्ति, एषः दण्डः दीर्घः अस्ति। ह्रस्वः अस्ति, दीर्घः अस्ति। रज्जुः ह्रस्वा अस्ति, रज्जुः ह्रस्वा अस्ति। रज्जुः दीर्घा अस्ति,
एषा रज्जुः ह्रस्वा अस्ति, एषा रज्जुः दीर्घा अस्ति। एतस्याः वेणी दीर्घा अस्ति, एतस्याः वेणी ह्रस्वा अस्ति। एतस्याः वेणी दीर्घा अस्ति, एतस्याः वेणी ह्रस्वा अस्ति। कस्याः वेणी दीर्घा अस्ति? मम वेणी दीर्घा अस्ति। कस्याः नासिका दीर्घा अस्ति? एतस्याः नासिका दीर्घा अस्ति। किं किं दीर्घमस्ति? गंगा नदी दीर्घा अस्ति। महात्मा गांधीजी मार्गः दीर्घः अस्ति। उत्तमम्। दण्डदीपं दीर्घः अस्ति। दण्डदीपः दीर्घः अस्ति। दण्डदीपः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। गजस्य शुण्डः दीर्घः अस्ति। गजस्य शुण्डा दीर्घा अस्ति। वदतु। गजस्य शुण्डः दीर्घा अस्ति। शारदायाः शाटिका दीर्घा अस्ति। रामायणकथा दीर्घा अस्ति। अहं दीर्घं वाक्यं वदामि। उत्तमम् उत्तमम्। स्थूलः अस्ति, स्थूलः अस्ति, कृशः अस्ति, कृशः अस्ति। अत्र कः स्थूलः अस्ति? भवान् स्थूलः अस्ति। गजः स्थूलः अस्ति। मम सखी स्थूला अस्ति। मम पिता कृशः अस्ति। मम अनुजा कृशा अस्ति। उत्तमम्। गणेशस्य उदरं स्थूलमस्ति, गणेशस्य उदरं स्थूलम् अस्ति। भीमः कथमस्ति? भीमः स्थूलः अस्ति। बकासुरः? बकासुरः स्थूलः अस्ति। घटोत्कचः? घटोत्कचः स्थूलः अस्ति। कुम्भकर्णः? कुम्भकर्णः स्थूलः अस्ति। उत्तिष्ठतु। भवतः नाम किम्? मम नाम अरुणः। हस्तम् उपरि करोतु। अरुणस्य हस्तः कृशः अस्ति, अरुणस्य हस्तः कृशः अस्ति। अरुणस्य हस्तः कथमस्ति? मम हस्तः स्थूलः अस्ति, मम हस्तः स्थूलः अस्ति। ह्रस्व दीर्घ स्थूल कृश। इन विरोधार्थक शब्दों का अर्थ आप आसानी से समझ गए होंगे, इसीलिए हम फिर से उनके अर्थ विवरण का प्रयास नहीं करेंगे। इदानीम् एकं सुभाषितं शृणुमः। यस्य कृत्यं न जानन्ति मंत्रं वा मंत्रितं परे कृतमेवास्य जानन्ति स वै पंडित उच्यते। यस्य कृत्यं न जानन्ति मंत्रं वा मंत्रितं परे कृतमेवास्य जानन्ति स वै पंडित उच्यते। स वै पंडित उच्यते। सुभाषितस्य अर्थः एवमस्ति। महापुरुषाः किं कुर्वन्ति इति न वदन्ति,
ते किं कार्यं कुर्वन्ति इति न वदन्ति, तेषां चिन्तनदिक् का इति न ज्ञायते, तेषां चिन्तनक्रमः अपि न ज्ञायते, परन्तु कार्यस्य अनन्तरं महत् फलं भवति, तद्दृष्ट्वा तेषां कृतं ज्ञायते। ते किं कृतवन्तः इति फलस्य दर्शन अनन्तरं ज्ञायते। जो मनुष्य अपने कार्य तथा कार्य योजना के बारे में किसी को कुछ ज्ञात नहीं होने देता, अर्थात उसे पूर्ण रूप से गुपित रखता है, कार्य के पूर्ण होने के बाद ही लोग उसे जान पाते हैं, ऐसे मनुष्य को ही विद्वान कहते हैं। अहम इदानीम एकां कथां वदामि। पुरातन काले एकः महाराजः आसीत्। सः चित्रकलां बहु प्रीणाति स्म। विशेषतः प्राकृतिकचित्रं तस्य बहु इष्टम्। एकदा सः चित्रं लेखितुं पर्वतस्य आरोहणं करोति। पर्वतस्य उपरि उपविशति। परितः सुन्दर प्राकृतिकदृश्यं। तस्य सन्तोषः भवति। सः लेखनसामग्रीः स्वीकरोति, सर्वं सम्यक् स्थापयति, चित्रलेखनस्य आरम्भं करोति। बहु सुन्दरतया चित्रं भवति। इतोपि वर्णः यत्र आवश्यकः तत्र सर्वत्र वर्णं लेपयति। महाराजस्य सन्तोषः भवति। परन्तु दूरतः कथं दृश्यते चित्रम् इति द्रष्टुं पृष्ठतः गच्छति। महाराजः एकं पदं, पदद्वयं, त्रीणि पदानि इति पृष्ठतः गच्छति। महाराजः चित्रमेव पश्यन् अस्ति। बहु सुन्दरदृश्यम्, आनन्दः भवति। इतोपि पृष्ठतः गच्छामि इति चिन्तयति। इतोपि पदद्वयं गच्छति, पश्यति, सुन्दरं दृश्यते। इतोपि पृष्ठतः गच्छति, परन्तु पृष्ठतः किञ्चित् दूरे एव एकः महान् खातः अस्ति। महान् खातः। यदि महाराजः पदद्वयं स्थापयति, महाराजः पतति। परन्तु तत्र एकः मेषपालः आगच्छति। सः पश्यति, अरे महाराजः पृष्ठतः गच्छति, तत्र महान् खातः अस्ति। इतः परं महाराजः पतिष्यति, अहं किमपि करोमि इति मेषपालकः चिन्तयति। किं करोमि? तदा तस्य प्रत्युत्पन्नमतित्वं कार्यं करोति। तस्य हस्ते दण्डः अस्ति। सः मेषपालकः दण्डं गृहीत्वा सम्यक् क्षिपति। चित्रस्य उपरि एव क्षिपति। चित्रं भग्नं भवति। महाराजस्य कोपः आगच्छति। मया बहु सुन्दर चित्रं लिखितं, बहु प्रयत्नं कृत्वा लिखितवान्, परन्तु एषः दुष्टः मेषपालः मम सुन्दर चित्रं नाशितवान्, तं मारयामि इति कोपेन मेषपालं पश्यति। मेषपालः भीत इव समीपे आगच्छति। तस्य भयं, महाराजस्य कोपः, इदानीं मां मारयति इति चिन्तयति। परन्तु तस्य अन्तरङ्गे एकं धैर्यमस्ति। महाराज, भवान् सुन्दरचित्रं लिखितवान्, परन्तु भवतः पृष्ठतः एव महान् खातः अस्ति, परन्तु भवान् न दृष्टवान्। यदि एकं पदं पृष्ठतः स्थापयति, भवान् महति खाते पतति, भवान् मृतः भविष्यति। तादृशप्रसङ्गे मया किं करणीयम्? अहं चिन्तितवान्, दण्डं स्वीकृत्य चित्रं ताडितवान्। चित्रं नष्टं भवतु नाम, परन्तु अस्माकं महाराजः जीवतु। यदि महाराजः जीवति, सुन्दरचित्राणि बहूनि लेखितुं शक्नोति। यदि महाराजः न भवति, अस्माकं सर्वेषां महत् दुःखं भवति। महाराजस्य जीवरक्षणम् अस्माकं महत् कर्तव्यम्। तदर्थम् अहं दण्डेन चित्रं ताडितवान्। यदि दोषः अस्ति, क्षाम्यतु भोः। मेषपालस्य वचनं श्रुत्वा महाराजस्य महान् सन्तोषः भवति। सः चिन्तयति,
भगवानेव एतं मेषपालं प्रेषितवान् मम जीवरक्षणार्थं मेषपालं भगवानेव प्रेषितवान् इति सन्तोषम् अनुभवति। मेषपालं गृह्णाति मेषपाल भवान् सामान्यः न अद्भुतकार्यं कृतवान् मम जीवरक्षणं कृतवान् मम महान् आनन्दः जातः भवते अहं पुरस्कारं ददामि इति तस्य पुरस्कारं करोति। मेषपालस्य वचनं श्रुत्वा महाराजस्य महान् आनन्दः अभवत्। सः मेषपालम् अभिनन्दितवान् स्व आस्थानं नीतवान् बालकस्य पितरमपि आहूतवान् बालकं पितरञ्च सत्कृतवान् तयोः प्रोत्साहनं दत्तवान् बालकं विद्याभ्यासार्थं प्रेरितवान् अग्रे बालकः उत्तम विद्वान् भवति स एव बालकः अग्रे महाराजस्य आस्थाने सचिवः अपि भविष्यति। कथायाः अर्थं ज्ञातवन्तः वा? धन्यवादः। नमो नमः। संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने कुछ विरोधार्थक शब्दों का अभ्यास किया। इस पाठ के आरंभ में हम उनका और भी अभ्यास करके कुछ नए विरोधार्थक शब्द भी जानेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे पुरातनं नूतनं बहु किंचित् दीर्घः ह्रस्वः इत्यादि शब्दान् ज्ञातवन्तः। तेषां बिन्दूनां पुनः स्मरणं किंचित् कुर्मः। भीमः बहु खादति। अहं किंचित् कार्यं करोमि। बहु खादामि किंचित् कार्यं करोमि। गंगा नदी दीर्घा अस्ति। रंगराव मार्गः ह्रस्वः अस्ति। मम घटी पुरातन घटी। मम युतकं नूतन युतकम्। भवन्तः वदन्ति वा? भवती वदतु। मम वस्त्रं नूतन वस्त्रं। मम घटी नूतन घटी। मम घटी नूतन घटी। मम घटी नूतन घटी। मम वेणी ह्रस्वा वेणी। उत्तमम्। मम उपनेत्रं पुरातन उपनेत्रम्। उत्तमम्। अहं बहु कोलाहलं करोमि। मम गृहं नूतन गृहम्। अहं बहु चाकलेहान् खादामि। नवदेहली मार्गे दीर्घः अस्ति। नवदेहल्यां मार्गः दीर्घः अस्ति। नवदेहल्यां मार्गः दीर्घः अस्ति। मम लेखनी पुरातनलेखनी। मम वेणी दीर्घः अस्ति। मम वेणी दीर्घा अस्ति। मम वेणी दीर्घा अस्ति। मम उत्तरीयं दीर्घः अस्ति। मम उत्तरीयं दीर्घम् अस्ति। मम उत्तरीयं दीर्घम् अस्ति। मम स्यूतः पुरातनस्यूतः। सः बहु खादति। अहं किञ्चित् जानामि।
पुनः वदतु। अहं किञ्चित् जानामि। अहं बहु जानामि किञ्चित् वदामि। उत्तमम्। अहं बहु मोदकं खादामि। देहली नगरे पुरातनभवनम् अस्ति। मम पाठशालां नूतनं पाठशाला। मम पाठशाला नूतनपाठशाला। पाठशाला नूतनपाठशाला। एषः वृक्षः उन्नतः अस्ति। एषः वृक्षः उन्नतः अस्ति। एषः वृक्षः वामनः अस्ति। वृक्षः कथमस्ति? वृक्षः कथमस्ति? पुरुषः कथमस्ति? पुरुषः कथमस्ति? अभिजितः उन्नतः अस्ति। सूरजः वामनः अस्ति। कः उन्नतः अस्ति? कः वामनः अस्ति? इन शब्दों का अर्थ विवरण करने की तो कोई जरूरत नहीं है ना? इदानीं वर्णवाचकानां परिचयं सम्पादयामः। शुकः, शुकस्य वर्णः हरितः। शुकस्य वर्णः कः? शुकस्य वर्णः हरितः। पर्णं, पर्णस्य वर्णः कः? पर्णस्य वर्णः हरितः। पुष्पस्य वर्णः पीतः। पुष्पस्य वर्णः कः? पुष्पस्य वर्णः पीतः। सेमन्ती पुष्पम्, सेमन्ती पुष्पस्य वर्णः कः? सेमन्ती पुष्पस्य वर्णः पीतः। काकस्य वर्णः कृष्णः। काकस्य वर्णः कः? काकस्य वर्णः कृष्णः। कृष्णफलकस्य वर्णः कः? कृष्णफलकस्य वर्णः कृष्णः। पत्रस्य वर्णः श्वेतः। पत्रस्य वर्णः कः? पत्रस्य वर्णः श्वेतः। दन्तस्य वर्णः कः? दन्तस्य वर्णः श्वेतः। क्षीरस्य वर्णः कः? क्षीरस्य वर्णः श्वेतः। आसन्दस्य वर्णः रक्तः। आसन्दस्य वर्णः कः? आसन्दस्य वर्णः रक्तः। स्वादुफलं, स्वादुफलस्य वर्णः कः? स्वादुफलस्य वर्णः रक्तः। अन्तः रक्तम् अस्ति। रक्तस्य वर्णः कः? रक्तस्य वर्णः रक्तः। उत्तिष्ठतु। वस्त्रस्य वर्णः नीलः। वस्त्रस्य वर्णः कः? वस्त्रस्य वर्णः नीलः। भित्तेः वर्णः कः? भित्तेः वर्णः नीलः। आकाशस्य वर्णः कः? आकाशस्य वर्णः नीलः। उत्तमम्। राष्ट्रध्वजः, राष्ट्रध्वजे त्रयः वर्णाः सन्ति। कः वर्णः? हरितः वर्णः। कः वर्णः? श्वेतः वर्णः। काषायः वर्णः। कः वर्णः? काषायः वर्णः। चक्रम् अस्ति। चक्रस्य वर्णः कः? चक्रस्य वर्णः नीलः। कः कः वर्णः अस्ति? हरितः, श्वेतः, काषायः, नीलः। ओ, चक्रस्य वर्णः कः? चक्रस्य वर्णः नीलः। राष्ट्रध्वजे कः कः वर्णः अस्ति? राष्ट्रध्वजे हरितः, श्वेतः, काषायः, नीलः वर्णः अस्ति। उत्तमम्। कस्य कः वर्णः इति इदानीं वदन्तु। मेघस्य वर्णः नीलः। उत्तमम्। पर्णस्य वर्णः हरितः। उत्तमम्। केशस्य वर्णः कृष्णः। उत्तमम्। हंसस्य वर्णः श्वेतः।
नीलकण्ठस्य कण्ठः नीलः क्षीरस्य वर्णः श्वेतः श्रीकृष्णस्य वर्णः नीलः। रंगों के नाम संस्कृत में कैसे बताने हैं यह तो आप जान ही गए होंगे। इन वर्णवाचक शब्दों की विशेषता यह है कि ये सभी शब्द पुल्लिंगी होते हैं, जैसे श्वेतः, पीतः, कृष्णः, नीलः, रक्तः, काषायः, हरितः आदि। अहम ईदृश फलम इच्छामि, तादृश फलम न इच्छामि। मम समीपे ईदृश घटी अस्ति, हस्तम् उपरि करोतु। तादृश घटी नास्ति, मम समीपे तादृश घटी नास्ति। भवत्याः समीपे कीदृश घटी अस्ति? मम समीपे ईदृश घटी अस्ति। भवतः समीपे ईदृश घटी अस्ति वा? अस्ति। मम समीपे तादृशघटी नास्ति। उत्तमम्। मम गृहे ईदृश कपिः अस्ति, कस्यापि गृहे ईदृश कपिः अस्ति वा? मम गृहे अपि तादृश कपिः अस्ति। भवत्याः गृहस्य कपिः ईदृश शब्दं करोति वा? मम भवत्याः गृहस्य कपिः ईदृश शब्दं करोति वा? तादृश शब्दं करोति। ओ महामर्कटः। इदानीम् अहं वस्तु प्रदर्श्य भिन्न भिन्न नाम वदामि। तादृश वस्तु भवतां गृहे अस्ति वा नास्ति वा इति वदन्तु। दण्डः। मम गृहे तादृश दण्डः नास्ति। उत्तमम्। अस्ति वा नास्ति वा? नास्ति। पुनः वदतु। मम गृहे तादृश दण्डः नास्ति। घटी। मम गृहे अपि तादृश घटी अस्ति। चषकः। मम गृहे अपि तादृश चषकः अस्ति। लेखनी। मम गृहे तादृशलेखनी अस्ति। पाञ्चालिका। मम गृहे तादृशपाञ्चालिका नास्ति। आसन्दः। मम गृहे तादृश आसन्दः अस्ति। उत्तमम्। कपिः। मम गृहे तादृश कपिः नास्ति। कृष्णफलकम्। मम गृहे तादृशकृष्णफलकः नास्ति। युतकम्। मम समीपे तादृशयुतकं नास्ति। करवस्त्रम्। मम समीपे तस्य करवस्त्रं नास्ति। ईदृश करवस्त्रम् अस्ति वा? मम समीपे तादृश करवस्त्रं नास्ति। उत्तमम् उत्तमम्। भवतः समीपे कीदृश वस्त्रम् अस्ति? मम समीपे कीदृश वस्त्र अस्ति? कीदृश वस्त्रम् अस्ति? ईदृश वस्त्रम् अस्ति। मम समीपे ईदृश वस्त्रम् अस्ति। मम समीपे ईदृश वस्त्रम् अस्ति। मम समीपे ईदृश घटी अस्ति। मम समीपे ईदृश घटी अस्ति। मम समीपे ईदृश युतकम् अस्ति। मम समीपे ईदृश उत्तरीयम् अस्ति। उत्तमम्। मम समीपे ईदृशं वस्त्रम् अस्ति। उत्तमम्। मम समीपे ईदृश उपनेत्रम् अस्ति। ईदृश कङ्कणं कस्यापि समीपे नास्ति। मम समीपे ईदृश कङ्कणम् अस्ति। ईदृशपत्रं कुत्र लभ्यते? तादृशपत्रम् अक्षरे लभ्यते। मम समीपे ईदृश करवस्त्रम् अस्ति। ईदृशवस्त्रं कस्यापि समीपं नास्ति। ईदृशकर्णकुण्डलम् अस्याः समीपे नास्ति। कस्यापि समीपे नास्ति। पुनः वदतु। ईदृशकर्णकुण्डलं कस्याः समीपे नास्ति। कस्याः अपि समीपे नास्ति। पुनः वदतु। ईदृशकर्णकुण्डलं कस्याः अपि नास्ति। कस्यापि समीपे नास्ति। मम समीपे ईदृशयुतकम् अस्ति। उत्तमम्। ईदृश, तादृश, कीदृश। इस तरह का, उस तरह का, किस तरह का, इस अर्थ में इन 3 शब्दों का प्रयोग किया जाता है। इदानीम् एकं नूतनम् अंशं जानीमः।
संदीपः क्रीडांगणं गच्छति क्रीडति संदीपः क्रीडितुं क्रीडांगणं गच्छति संदीपः क्रीडितुं क्रीडांगणं गच्छति संदीपः किमर्थं क्रीडांगणं गच्छति संदीपः क्रीडितुं क्रीडांगणं गच्छति उत्तमम् बालकः विद्यालयं गच्छति पठति बालकः पठितुं विद्यालयं गच्छति बालकः किमर्थं विद्यालयं गच्छति बालकः पठितुं विद्यालयं गच्छति उत्तमं पठति पठितुं क्रीडति क्रीडितुं खादति खादितुं जानाति ज्ञातुं वदति वक्तुं पिबति पातुं पिबति पातुं पिबति पातुं गच्छति गन्तुं आगच्छति आगन्तुं उत्तिष्ठति उत्थातुं उत्थातुं उत्तिष्ठति उत्थातुं उपविशति उपातुं उपवेष्टुम् उपविशति उपवेष्टुं जानाति ज्ञातुं करोति कर्तुं कर्तुं करोति कर्तुं शृणोति श्रोतुं शृणोति श्रोतुं वदति वक्तुं शृणोति श्रोतुं खादति खादितुं खादति खादितुं ददाति दातुं दातुं ददाति दातुं पश्यति दृष्टो द्रष्टुं पश्यति द्रष्टुम् इदानीम् अन्यविध अभ्यासं कुर्मः अहम् एकं वाक्यं वदामि यथा बालकः विद्यालयं गच्छति भवन्तः बालकः विद्यालयं गन्तुम् इच्छति इति वदन्तु ज्ञातं वा ज्ञातम् रमेशः क्रिकेट् क्रीडति रमेशः क्रिकेट् क्रीडितुम् इच्छति राघवः पठति राघवः पठितुम् इच्छति मुकेशः वदति मुकेशः वक्तुम् इच्छति लता क्रीडति लता क्रीडितुम् इच्छति वेङ्कटेशः चालयति वेङ्कटेशः चालयितुम् इच्छति महेशः चलनचित्रं पश्यति महेशः चलनचित्रं द्रष्टुम् इच्छति षण्मुखः गृहे वासं करोति षण्मुखः गृहे वासं कर्तुम् इच्छति षण्मुखः गृहे वासं कर्तुम् इच्छति वासुदेवः देहलीं गच्छति वासुदेवः देहलीं गन्तुम् इच्छति महिला आभरणं धरति महिला आभरणं धरितुम् इच्छति धर्तुम् इच्छति महिला आभरणं धर्तुम् इच्छति पुरुषः शक्तिं प्रदर्शयति पुरुषः शक्तिं प्रदर्शयितुम् इच्छति पंडितः कथां वदति पंडितः कथां वक्तुम् इच्छति वक्तुम् इच्छति पंडितः पंडितः कथा वक्तुम् इच्छति गायकः गीतं गायति गायकः गानं गातुम् इच्छति ये सब तुमुन प्रत्ययान्त रूप है इसीलिए इन शब्दों के अंत में तुम ऐसे सुनाई देता है जैसे गन्तुम पठितुम लेखितुम आदि। इदानीं वयम् एकं सुभाषितं शृणुमः। मातृवत्परदारेषु परद्रव्येषु लोष्टवत् मातृवत्परदारेषु
परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः स पंडितः। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। सर्वदा पंडितः उदारदृष्ट्या पश्यति। पंडितः इत्युक्ते सज्जनः। सज्जनः अन्य भगिनीः अन्य महिलाः कथं पश्यति? अन्य भगिनीः सः मातरः इत्येव चिन्तयति, तया दृष्ट्या एव पश्यति। एवमेव बहूनां समीपे धनं भवति, सम्पत् भवति। सज्जनः कया दृष्ट्या पश्यति? सः तत् धनं, परेषां धनं मृत्तिकाम् इव पश्यति। तद्धनं मृत्तिका समाना इत्येव चिन्तयति। एवमेव प्राणिनः जीवन्ति प्रपञ्चे। प्राणिनां विषये सज्जनस्य व्यवहारः कथं भवति? यथा स्वस्य विषये मृदुतया श्रेष्ठतया व्यवहारं करोति, तथैव सर्वप्राणिभिः सह व्यवहारं करोति। एवं पंडितस्य दृष्टिः सर्वदा विशाला भवति। तादृशः एव पंडितः इति उच्यते। सुभाषितस्य अर्थः ज्ञातः वा? दूसरों की स्त्रियों को माता के समान, दूसरे के धन को पत्थर के समान और सभी प्राणियों को अपने जैसा जो देखता है वही पंडित कहलाता है। अहम इदानीम् एकां कथां वदामि। एकः ग्रामः, ग्रामे एकः सत्पुरुषः, सः बहु सज्जनः। सः जीवनार्थं धनस्य संग्रहं न कृतवान्, भिक्षाटनवृत्त्या जीवनं करोति स्म। भिक्षाटनं करोति, जीवनं करोति, धनसंग्रहं न करोति। प्रतिदिनं तपः करोति। प्रातःकाले, मध्याह्ने, रात्रौ एवं तदा तदा तपः करोति। तपः करोति, मनसः संस्कारः भवति। तत्कारणतः तस्य मनः शुद्धं सात्विकम् अस्ति। एका शक्तिः आगता तपसः प्रभावेण। तस्य मनसः एका शक्तिः आगता। का सा शक्तिः? अन्यस्याः मनसि अथवा अन्यस्य मनसि यः भावः भवति, तं भावं सः सज्जनः ज्ञातुं शक्नोति। सः सत्पुरुषः तपसः प्रभावेण एव तत्सर्वं ज्ञातुं शक्नोति स्म। एकदा सः अन्यं ग्रामं गच्छति। सः ग्रामः दूरे अस्ति। मार्गे आयासः भवति। समीपे एकं कुटीरं पश्यति। तत्र गच्छति, स्वामिनं पृच्छति, कृपया किञ्चित् जलं ददातु। यजमानः आगच्छति, जलं ददाति। यदा किञ्चित् पिबति, तस्य मनसि किमपि भवति। सः चिन्तयति, जलं पर्याप्तं, गच्छामि इति त्वरां करोति। तदा गृहस्य स्वामी वदति, भोः न गच्छतु, किञ्चित् क्षीरं ददामि, क्षीरं स्वीकरोतु। परन्तु एषः सज्जनः वदति, नैव अहं गच्छामि। परन्तु गृहस्वामी बहु आग्रहं करोति। अन्तः गच्छति, क्षीरमानयति। बहु आग्रहकारणतः सः सज्जनः तिष्ठति, क्षीरं
गृह्णाति। सज्जनः स्वीकृतवान् आग्रहकारणतः, परन्तु हस्तेन किञ्चिदेव क्षीरं पीतवान्। तदा एव तस्य मनसि एकविधस्पन्दनम् अभवत्। सः गृहस्वामिनं पृष्टवान्, भवतः गृहे धेनुः अस्ति वा? गृहस्वामी वदति, आम् अस्ति। पुनः सत्पुरुषः पृच्छति, एकवारं द्रष्टुमिच्छामि। अस्तु आगच्छतु इति सत्पुरुषं गृहस्वामी नयति। सत्पुरुषः धेनुं पश्यति, धेनोः कण्ठे बन्धनमस्ति, बन्धनमपि पश्यति, धेनोः बहिर्गमन मार्गमपि पश्यति। तदा गृहस्वामी पृच्छति, किमर्थं भवान् तथा पश्यति? तदा किमपि नास्ति इति सत्पुरुषः वदति। तदा पुनः एषः गृहस्वामी आग्रहं करोति, वदतु वदतु। अस्तु इति सत्यं वदति। एषा धेनुः भवदीया धेनुः न, कुतश्चित् चोरिता धेनुः, सत्यं वा न वा? तदा गृहस्वामिनः मुखं म्लानं भवति। सत्यं, परन्तु भवान् कथं ज्ञातवान् इति पृच्छति। तदा एषः वदति, सत्पुरुषः, भोः गृहस्वामिन्, भवान् क्षीरं दत्तवान्, तदा मम मनसि विकारः समुत्पन्नः, मम मनसि अपि अहं चोरयामि इति भावः उत्पन्नः। तदर्थम् अहं गोष्ठं गत्वा सर्वं दृष्टवान्, परन्तु यदा चौर्यं करणीयमेव इति महती इच्छा अभवत्, अहं गन्तुं त्वरां कृतवान्। एवम् आहारस्य प्रभावः मनसः उपरि भवति। चोरः यदि आहारं ददाति, मनुष्यस्य अपि चौर्यबुद्धिः भवति। एवमेव एतस्मिन् सन्दर्भे अभवत्। अहं चिन्तितवान्, एषा धेनुः चोरिता धेनुः, तदर्थं मम मनसि अपि चौर्यं करणीयम् इति बुद्धिः उत्पन्ना। सत्यं वा न वा? एषा धेनुः चोरिता वा न वा? तदा गृहस्वामी स्वात्मनः दोषम् अङ्गीकरोति। सत्यम्, इतः परम् अहम् एतां धेनुं मम गृहे न स्थापयामि, एतस्य यजमानाय प्रत्यर्पयामि इति वदति, प्रत्यर्पयति च। कथायाः अर्थः ज्ञातः किल? धन्यवादः। नमो नमः। नमो नमः। Thank you.